श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकनवतितमः सर्गः रुधिरक्लिन्नगात्रस्तु लक्ष्मणशुभलक्षणः बभूव हृष्टस्तं हत्वा शत्रुजेतारमाहवे ततः सज्जाम्भवन्तं च हनुमन्तं च वीर्यवान् सन्निपत्य महातेजस्तांश सर्वान् वनौकसः आजगाम ततः शीघ्रं यत्र सुग्रीवराघवौ विभीषणम् अवष्टभ्य हनुमन्तं च लक्ष्मणः ततो राममभिक्रम्य सौमित्रिरिव अभिवाद्य च तस्थो भ्रातृसमीपस्थः शक्रस्येन्द्रानुजो यथा निष्ठनन्निव जागत्य राघवाय महात्मने आचक्षे तदा वीरो घोरमिन्द्रजितो वधम् रावणे स्तुषिरच्छिन्नम् लक्ष्मणेन महात्मना न्यवेदयत रामाय तदा हृष्टो विभीषणः श्रुत्वैव तु महावीर्यो लक्ष्मणेनेन्द्रजिद्वदम् प्रहर्षमतुलल्लेभे वाक्यं चेदमुवाचः साधु लक्ष्मण तुष्टेऽस्मि कर्म चासुकरं कृतं रावणे हि विनाशेन जितमित्युपधारय सतं शिरस्युपाघ्राय लक्ष्मणं कीर्तिवर्धनं लज्जमानं बलात् स्नेहात् अङ्कमारोप्य वीर्यवान् उपवेश्य तमुत्संगे परिष्वज्याव पीडितं भ्रातरं लक्ष्मणं स्निग्धं पुनः पुनरुदैक्षत शल्यसंपीडितं शस्तं निःश्वसन्तं तु लक्ष्मणं रामस्तु दुःखसंतप्तं तं तु निःश्वासपीडितं मूर्ध्नि चैनमुपाघ्राय भूय संस्पृश्य च त्वरन् उवाच लक्ष्मणं वाक्यम् आश्वास्य पुरुषशभः कृतं परमकल्याणं कर्म दुष्करकर्मणा अद्य मन्येह ते पुत्रे रावणं निहतं युधि अद्याहं विजयी शत्रौ हते तस्मिन् दुरात्मनि रावणस्य नृशंसस्य निष्ठया वीर त्वया रणे छिन्नो हि दक्षिणो बाहुः सहितस्य व्यपाश्रयः विभीषण हनुमद्भ्यां कृतं कर्म महद्रणे अहोरात्रैस्त्रिभिर्वीरः कथञ्चिद् विनिपातितः निरमित्रः कृतोऽस्मद्य निर्यास्यति हि रावणः बलव्यूहेन महता निर्यास्यति हि रावणः बलव्यूहेन महता श्रुत्वा पुत्रं निपातितं तं पुत्रवद संतप्तं निर्यान्तं राक्षसार्धपं बलेनावृत्य महता निहनिष्यामि दुर्जयं त्वया लक्ष्मणनाथेन सीता च पृथिवी च मे न दुष्प्राता हते तस्मिन् चक्रजेतरि चाहवे सतं भ्रातरमाश्वास्य परिष्वज्य च राघवः रामः सुषेणं मुदितः समाभाष्येदमब्रवीत् विशल्योऽयं महाप्राज्ञः सौमित्रिर्मित्रवत्सलः यथा भवति सुस्वस्थस्तथा त्वं समुदाचर विशल्यस्त क्रियतां क्षिप्रं सौमित्रिर्मित्रवत्सलः रुक्षवानरसैन्यानां शूराणां द्रुमयोधिनां ये चाप्यन्ते युध्यन्ति सशल्या व्रणिनस्तता तेऽपि सर्वे प्रयत्नेन क्रियतां सुखिनस्तता एवमुक्तः स रामेण महात्मा हरि उतपः लक्ष्मणाय ददौ नस्तः सुषेणः परमौषधं सतस्य गन्धमाघ्राय
विशल्य समपद्यत तदा निर्वेदनश्चैव संरुद्ध प्राणयेव च विभीषण मुखानां च सुहृदां राघवाज्ञया सर्ववानर मुख्यानां चिकित्सामकरोत् तदा ततः प्रकृतिमापन्नो हृतशल्यो गतक्लमः सौमित्री मुमुदे तत्र क्षणेन विगतज्वरः तदैव रामप्लवगाधिपस्तदा विभीषणश्चक्षपतिश्च वीर्यवान् अवेक्ष्य सौमित्रिमरोगमुस्थितं मुदास सैन्यासुचितं सुचिरं महर्षिरे जगर्षिरे अपूजयत् कर्म स लक्ष्मणस्य सुदुष्करं दाशरथिर्महात्मा बभूव हृष्टो युधि वानरेन्द्रो निशम्यतं शक्रजितं निपातितम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकनवतितमः सर्गः।